ॐ श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ सप्तदशोऽध्यायः श्रद्धात्रय विभागयोगः। अर्जुन उवाच, ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमः। श्रीभगवानुवाच, त्रिविधा भवति श्रद्धा, देहिनां सा स्वभावजा, सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत, श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः, प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः, दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः। कर्षयन्तः शरीरस्थं भूतग्राममचेतसः, मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्वपि सर्वस्य त्रिविधो भवति प्रियः, यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुस्सत्त्वबलारोग्यसुखप्रीतिविवर्धनाः, रस्या स्निग्धा स्थिरा हृद्याः, आहारा सात्विकप्रियाः। कट्वं ललवणात्युष्णतीक्ष्णरूक्षविदाहिनः, आहारा राजसस्येष्ठाः, दुःखदोषामयप्रदाः। यातयामं गतरसं भूतिपर्युषितं जयत्, उच्छिष्टमपि च मेध्यं भोजनं तामसप्रियम्। ॐ श्रीकृष्णार्पणमस्तु।